गंगाजल समाश्रुतं समर्पितं मया भक्त्या शुद्ध स्नानीय। ओम विष्णुपदाय जगन्नाथाय स्नानीय स्नान स्नान उद्घाटन स्नानार्थ आचर्य उपचार देव गृहाण जुगवताराय प्रभु तव पूजा करनीय कृपा हे जगत कल्याण हे करे। श्रीखंड दिव्य गंधार्य गंधोत्तम विलेपन श्रेष्ठ शंकर गुरुदेवाय धर्मनाथाय गंधमुद्राधर श्रीजलधारण उपचार देवा गृह चरम पद प्रभु तव पूजा करनीय कृपा जगत कल्याण हे करे। माल्यादिनी सुगंधिनी मालत्यादिन वै प्रभु मया नीतानि पुष्पाणि गृहाण चरम पाद। ॐ गुरुदेवाय जगन्नाथाय पुष्पाणि बहुशतं पुष्पमुद्राधर श्रीधरधारण पद्यादि प्रथम वस्त्रपदर्शकरं दृश्य। उपचारैमदेव गृहाणं जगन्नाथः प्रभु तव पूजा करिष्यामि सर्वकल्याण हेतव। तुलसी रूपाञ्च रत्नरूपाञ्च मञ्जरी भवमुख्य प्रदातभ्य अर्पयामि हरिप्रिया। ॐ गुरुदेवाय जगन्नाथाय तुलसी मञ्जरी समर्पयामि। तुलसी मुद्राधर श्रीजलधारक दद्या उपचारामि मङ्गलदेवा गृहाः सुकान्ते सुत प्रभु तव पूजा करमि अत्र ये जगत कल्याण हे तवे। हरे गुणभद्रास्वरिता मृतान् मङ्गलप्रदः आनिस्तंस्तव पूजारथ गृहाण शरवनाथ। ॐ गुरुदेवाय जगन्नाथाय दुर्वाङ्कुरान् समर्पयामि। हरियं भूपं दीपं पत्रं गृहीत्वा गणसपतिरसभूतो गन्धार्य गन्धोत्तमः अग्रेय सर्वदेवानां धूपय प्रतिगृह्यता सायज्ञवक्ति संयुक्ता मणिना जगितं मया दीपं गृहाण जगस्व त्रैलोक्य तिमिरापहं। ॐ क्लीं गुरुदेवाय जगन्नाथाय धूपं स्वाहा दीपं स्वाहा धूपदीपमुद्रादर्शे धूपदीप्यन्ते आचमनीय सदा। हरि ओम्। नेत्राभरणमन्त्रेण विच्छनादि संस्रव्य। हरि ओम्। ओम विज्ञान प्रज्ञान जटारण शैव सकलीकरणं अवगुण्ठन then मुद्रां वृद्धिकरणं महामुद्रा परमीकरणानि। ओम धर्माय नमः ज्ञानाय नमः प्रज्ञाय नमः ऐश्वर्याय नमः ब्रह्मणे नमः मध्य महालक्ष्मी नमः। नैवेद्य अर्चन गंध पुष्पक तुलसी समर्पयामि। हस्ते तुलसी दलं गृहीत्वा ओम ब्रह्मा विष्णु महेश्वर त्रिविद्यं नीलकं गुणः जलेकलप्रय सत्यगं बुद्धिय स्वदनं नमः। जमुनस्य सरस्वती आकाश वसुन्ति गन्तु परिषदति गच्छ संभवं भूत भूत महाकाल भूत सावरित चक्रकीर्णमिद्दोः सुविष्टनं नमः। ओम गुरुदेवाय धर्मनाथाय अमृत नैवेद्य अमृत प्रस्तरणमसे। ओम प्राणाय ओम अपानाय ओम व्यानाय ओम उदराय ओम समनाय नैवेद्य समर्पयामि। समर्पय नैवेद्यन्ते। हरे ओम। केशव कृपा सागर भक्त बंधु जगत्पते अदैत्य गोपिका कान्त गुरुस्वामी नमोऽस्तुते। नवनीरद श्यामाङ्ग भक्त प्रिय सदा हरि स्वयंभो चरम पद मुक्ति मोक्ष प्रदायक। विष्णुदेवाय धर्मनाथाय श्री अवरविष्णुदेवताय श्रीपादुकाय पुष्पाञ्जलि समर्पयामि नमस्करोमि। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मनः वा प्रकृते स्वभावं करोमि यदत् सकलं परस्मै गुरुदेवाय समर्पयामि। मन्त्रहीन क्रियाहीन भावभक्त्यन्यथा कृतं यद पूजितं मया देव परिपूर्ण तदस्तु मे। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। କଦଳୀ ଛଡ଼େଇ ପକା, ନନ୍ଦିଆ ଟା ନେଇଆ।